सहस्रनामसन्तुष्टां देविकां त्रिशतीप्रियां शतनामस्तुतिप्रीतां ललिताम्बां नमाम्यहं। चतुर्भुजां चिदाकारं चन्दुषष्टिकलात्मिकां भक्त्यार्तिनाशिनीं नम्यां ललिताम्बां नमाम्यहं। कञ्जपत्रायदाक्षीं तां कल्याणगुणशालिनीं कारुण्यसागरां कान्तं ललिताम्बां नमाम्यहम्। आदिरूपां महामायं शुद्धजाम्बूनदप्रभां सर्वेशनायिकां शुद्धां ललिताम्बां नमाम्यहम्। भक्तकाम्यप्रदां भव्यां भण्डासुरवधोद्यतां बन्धत्रयविमुक्तां च ललिताम्बां नमाम्यहम्। भूतिप्रदां भुवनस्त्यां ब्राह्मणाद्यैर्नमस्कृतां ब्रह्मादिभिसर्चिताण्डां ललिताम्बां नमाम्यहम्। रूप्यनिर्मितवक्षोजा भूषणामुन्नतस्थानां कृशकट्वनितां रम्यां ललिताम्बां नमाम्यहम्। माहेश्वरीं मनोगम्यां ज्वालामालाविभूषितां नित्यानन्दां सदानन्दां ललिताम्बां नमाम्यहम्। मञ्जुसम्भाषणीमेयां स्मितास्वाममितप्रभां मन्त्राक्षरमयीं मायां ललिताम्बां नमाम्यहम्। संसारसागरत्रात्रीं सुराभयविदायिनीं राजराजेश्वरीं नित्यं ललिताम्बां नमाम्यहम्।